विंशति पत्र पूजा सुमुखाय नमः माची पत्रं पूजयामि गणाधिपाय नमः बृहति पत्रं समर्पयामि उमापुत्राय नमः बिल्वपत्रं पूजयामि गजाननाय नमः दूर्वारयुग्मं पूजयामि हरसूनवे नमः दत्तूरपत्रं पूजयामि लंबोदराय नमः बदरीपत्रं पूजयामि गृहाग्रजाय नमः अपामार्गपत्रं पूजयामि गजकर्णाय नमः तुलसीपत्रं पूजयामि एकदन्ताय नमः चूतपत्रं पूजयामि विकटाय नमः करवीरपत्रं पूजयामि भिन्नदन्ताय नमः विष्णुकान्तपत्रं पूजयामि वटवे नमः दाडिमीपत्रं पूजयामि सर्वेश्वराय नमः देवदारुपत्रं पूजयामि फालचन्द्राय नमः मरुवकपत्रं पूजयामि हेरम्भाय नमः सिन्धुवारपत्रं पूजयामि शूर्पकर्णाय नमः जाजीपत्रं पूजयामि सुराग्रजाय नमः गण्डकीपत्रं पूजयामि विभवक्त्राय नमः शमीपत्रं पूजयामि विनायकाय नमः अश्वत्थपत्रं पूजयामि అశ్వత్థపత్రం అంటే అలా ఇది ఉంటుంది చూడు ఈ ఆకు ఇంక తెచ్చున్నాను దీపల పత్ర सुरसेविताय नमः अर्जुनपत्रं पूजयामि कपिलाय नमः आर्कपत्रं पूजयामि श्रीगणेश्वराय नमः 21 पत्राणि पूजयामि अला